हरिः ॐ स्वस्ति ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्म अवचोर्ध्वात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्म स्थिरैरङ्गैस्तुष्टवागं सस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना पोषणं ब्रह्मणस्य न वयं भगवन्तस्याम तन्त्वा भग सर्व इज्जो हवेमि स न भगपुर एता भवेह समध्वरा योषसो न मन्ददधिक्रावे वशुचये पदाय वाचेनं भगन्नारथमिवाश्वावाजिन आवहन्तो अश्वावतीर्गोमतीर्न उषासो वीरवती सदमुच्छन्तु भद्राः हृतन्दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः योमाग्ने भागिनगुं सन्तमथा भागं च कीर्षति भागमग्ने तङ्कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः ॐ नो मुखाकरत्प्रण आयोगं शितारिषत् आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्घमामवो यस्य क्षयाय जिन्मथा आपो जनयता च नः हिरण्यवर्णः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भं दध्रे विरूपास्तान आपश्यज्ञस्यो न भवन्तो यासागं राजा वर्णो याति मध्ये सत्यान्वृते अवपश्यञ्जनानाम् मधुश्चतश्चतयो याः पावकास्तान आपश्यज्ञस्यो न भवन्तो यासान् देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् पयसोन्दन्ति शुक्रास्तान आपश्यज्ञस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्यवया तन्वो प्रस्पृशत त्वचम् मे सर्वागम् अग्नेगुम् रप्सुषतो हुवे वो मयि वर्जो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्नेष्ठाः तया मदन्तः सदमाद्येषो वयग्स्यामपतयोरयेण वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रुभिः वर्षिष्ट्यैर्देवमन्मभिः अग्ने रक्षैः पुनाहि मा एन देवा अपुनता एनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे
यः पावमानीरध्येते ऋषिभिः संभृतकम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पेर्मधोदकम् पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः पावमानीर्दिशन्तु नः इमम् लोकमतो अमुम् कामान् समर्दयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि कृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वनृतकम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेदमानो वरुणेह बोध्यर्षगम् समान आयुः प्रमोषीः वास्तोष्पदे प्रतिजाहि यस्मान् स्वावेशो अनमीवो भवानः यत्त्वे महे प्रतितन्नो जुषश्वशन्न एधि द्विपदे शञ्चतुष्पदे वास्तोष्पदे शग्मया सकम् सदा ते सक्षीमहिरण्मया गातुमत्या आवहक्षेम उत योगे वरन्नो योऽयम् पात स्वस्तिभिः सदा नः वास्तोष्पदे प्रतरणनो येन येति गोभिरश्वेभिरिन्दो अजरासस्ते सख्ये स्यामपि तेव पुत्रान् मृदिनो जुषस्व अमीवः वास्तोष्पदे विश्वरूपाण्याविशन् सख